जय श्री कुल देवता नारायण, जो स्वयं सृष्टि के रक्षक हैं, जिनका नाम लेते ही पाप, पीड़ा और संकट जलकर राख हो जाते हैं, आज प्रस्तुत है उन्हीं नारायण का दिव्य रक्षा कवच पाठ, जिसके 11 पाठ हर भय शत्रु संकटों को दूर करते हैं, हर दिशा से दिव्य सुरक्षा प्रदान करते हैं, जीवन को धन समृद्धि और आशीर्वादों से भर देते हैं। तो आइए प्रारंभ करते हैं इस दिव्य कवच पाठ को। श्री नारायण रक्षा कवचम। नारायणं मम शिरः पातु लोकनाथो दयानिधिः, शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः, लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः, चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः, कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः, वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः, स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः, नाभौ दामोदरः पातु कटौ केशव एव च, ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः, पदयोर्नित्य गोविन्दो विष्णुः पातु सर्वतः, दश दिक्प्रतियोगी मां पातु वैकुण्ठवासी, योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः, सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः, सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः, संग्रामे विजयं दद्यात् संकटे तारको हरिः, गहने मार्गदुर्गेषु विषमेषु च रक्षकं, शयनं गमनं चैव भोजनं कर्म सत्त्वतः, सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः, सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः, शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः, लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः, चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः, कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः, वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः, स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः, नाभौ दामोदरः पातु कटौ केशव एव च, ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः, पदयोर्नित्य गोविन्दो विष्णुः पातु सर्वतः, दश दिक्प्रतियोगी मां पातु वैकुण्ठवासी, योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः, सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः, सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः, संग्रामे विजयं दद्यात् संकटे तारको हरिः, गहने मार्गदुर्गेषु विषमेषु च रक्षकं, शयनं गमनं चैव भोजनं कर्म सत्त्वतः, सदा मे पातु नारायणः। स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरु श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातो कटौ केशव एव च। ऊरू श्रीपति पातो जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। संग्रामे विजयं दद्यात् संकटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरू श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। संग्रामे विजयं दद्यात् संकटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरू श्रीपतिपातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। संग्रामे विजयं दद्यात् संकटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरू श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः। सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। संग्रामे विजयं दद्यात् संकटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः। शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः। चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः। वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः। स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च। ऊरू श्रीपति पातु जानुयुग्मं त्रिविक्रमः। पदयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः। दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापहः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। संग्रामे विजयं दद्यात् संकटे तारको हरिः। गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः। सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः। सर्वत्र विजयी स्याच्च नारायण प्रसादतः। श्रीनारायण रक्षा कवचम श्रीनारायणार्पणमस्तु।